वीतरागभयक्रोध मन्मया मामुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागता ये यातमं प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्यपाद सर्वसा काक्षन्ता कर्मणां सिद्धिं यजन्ता इह देवता क्षिप्रिं हि मनुष्ये लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कव्योऽप्यत्रामोहितः तत्ते कर्म प्रवक्ष्यामि मा ज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यापि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मयः पश्येत् अकर्मणि च कर्मयः स बुद्धिमानु मनुष्येषु स युक्तिकृत्स्नकर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्ता कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् सरोचिषः निराशीर्यत चित्तात्मा यत्र सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वाहीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते।